चतुस्त्रिंशः सर्गः। श्रीरामलक्ष्मणयोः क्षेमवृत्तान्तः। तस्या तद्वचनं श्रुत्वा हनुमान् हरियूतपः दुःखाविभूताया सान्त्वमुत्तरमब्रवीत्। अहं रामस्य सन्देशात् देवी दूतस्तवागतः। वैदेही कुशली रामस्त्वां च कौशलमब्रवीत्। यो ब्राह्ममस्त्रं वेदांश्च वेदविदां वरः स त्वां दाशरथी रामो देवी कौशलमब्रवीत्। लक्ष्मणश्च महातेजा भर्तुस्ते अनुचर प्रियः कृतवान् शोकसन्तप्तः शिरसा ते अभिवादनम्। तातयोः कुशलं देवी निशम्य नरसिंहयोः प्रीतिसंहृष्ट सर्वाङ्गी हनुमन्तमतब्रवीत्। कल्याणी बतगातेयं लौकिकी प्रतिभाति मे एति जीवन्तमानन्दो नरं वर्षशतादपि। तया समागते तस्मिन् प्रीतिरुत्पादिताद्भुता परस्परेण चालापं विश्वस्तौ तौ प्रचक्रतुः। तस्या तद्वचनं श्रुत्वा हनुमान् हरियूथपः सीताया शोकदीनायाः समीपमुपचक्रमे। यथा यथा समीपं स हनुमानुपसर्पति तथा तथा रावणं सा तं सीता परिशङ्कते। अहो दिग्दुष्कृतमिदं कथितं हि यदस्य मे रूपान्तरमुपगम्य स एवायं हि रावणः। रामशोकस्य शाखां सा विमुक्त्वा शोककर्षिता तस्यामेवानवद्याङ्गी धरण्यां समुपाविशत्। हनुमानपि दुःखातां तां दृष्ट्वा भयमोहिताम् अवन्दत महाबाहुस्ततस्तां जनकात्मजां। सा चैनं भयवित्रस्ता भूयो नैवाभ्युदैक्षत। तं दृष्ट्वा वन्दमानं तु सीता शशिनिबाणना अब्रवीत् दीर्घमुच्छ्वस्य वानरं मधुरस्वरा मायां प्रविष्टो मायावी यदि त्वं रावण स्वयम् उत्पादयसि मे भूयः सन्तापं तन्न शोभनं। त्वं परित्यज्य रूपं यः परिव्राजकरूपवान् जनस्थाने मया दृष्टस्त्वं स एवासि रावणः। उपवासकृशां दीनां कामरूपनिशाचर सन्तापयसि मां भूयः सन्तप्तां तन्न शोभनम्। अथवा नैतदेवं हि यन्मया परिशङ्कितं मनसो हि मम प्रीतिरुत्पन्ना तव दर्शनात्। यदि रामस्य दूतस्त्वं गतो भद्रमस्तु ते पृच्छामि त्वां हरिश्रेष्ठ प्रिया राम कथां हि मे। गुणान् रामस्य कथय प्रियस्य मम वानर चित्तं हरसि मे सौम्य नदीकूलं यथारयः। अहो स्वप्नस्य सुखता याहमेवं चिराहृतां प्रेषितं नाम पश्यामि राघवेण वनौकसं। स्वप्ने अपि यद्यहं वीरं राघवं सा लक्ष्मणं पश्येयं नावसीदेयं स्वप्नोऽपि मम मत्सरी। नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरं न शक्योऽभ्युदयः प्राप्तुं प्राप्तश्चाभ्युदयो मम। किं नु स्याच्चित्तमोहोऽयं भवेद्वात गतिस्प्रियम् उन्मादजो विकारो वा चार्यं मृगतृष्णिका। अथवा नायमुन्मादो मोहोऽप्युन्मादलक्षणः सम्बुध्ये चाहमात्मानमिमं चापीव नौकसम्। इत्येवं बहुधा सीता सम्प्रधार्य बलाबलं रक्षासां कामरूपत्वान्नेनेतं राक्षसाधिपम्। एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा न प्रतिव्याजहारात वानरं जनकात्मजा। सीताया चिन्तितं बुद्ध्वा हनुमान् मारुतात्मजः स्तोत्रानुकूलैर्वचनैस्तदा तां समहर्षयत्। आदित्य इव तेजस्वी लोककान्तः शशीयता राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा। विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाग्देवो वाचस्पतिर्यथा। रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोधप्रहर्ता च श्रेष्ठो लोके महारथः। बाहुच्छायामवष्टब्धो यस्य लोको महात्मनः अपकृष्य श्रमपदान् मृगरूपेण राघवम्।
शून्येनापनीतासि तस्य द्रक्ष्यसि यत्फलम् अचिराद् रावणम् सङ्ख्येयो वदिष्यति वीर्यवान् दोषाभिमुक्तैरिषुभिर्ज्वलद्भिरिव पावकैः तेनाहम् प्रेषितो दूतस्त्वत्सकाशमिहागतः त्वद्वियोगेन दुःखातः स त्वाम् कौशलमब्रवीत् लक्ष्मणश्च महातेजः सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः स त्वाम् कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानरमुख्यानाम् स त्वाम् कौशलमब्रवीत् नित्यम् स्मरति ते रामः स सुग्रीवः स लक्ष्मणः दिष्ट्या जीवसि वैदेही राक्षसी वशमागता अचिराद्रक्ष्यसे रामम् लक्ष्मणम् च महाबलम् मध्ये वानरकोटीनाम् सुग्रीवम् चामितौजसम् अहम् सुग्रीव सचिवो हनुमान् नाम वानरः प्रविष्टो नगरीम् लङ्काम् लङ्घयित्वा महोदधिम् कृत्वा मूर्ध्निपदन्यासम् रावणस्य दुरात्मनः त्वाम् द्रष्टुमुपयातोऽहम् समाश्रित्य पराक्रमम् नाहमस्मि तथा देवी यथा मामवगच्छसि विशङ्का त्यज्य तामेषा श्रद्धस्व वदतो मम इति श्रीमद् रामायणे सुन्दरकाण्डे 34 सर्गः।